ॐ श्रौत्रार्हन्ति जणैर्वण्यैर्महर्षिभिर्हरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र बुहादिप्रकरणे भवामः। बुहादिप्रकरणस्य अस्माकं क्रमे तत्र 53 पाठः गतपाठः प्रवृत्तः। अस्मिन् 53 पाठे तत्र सर्वादौ अस्माभिः क्लिदि परिदेवने इत्यस्य धातोः अवशिष्टानि रूपाणि लिडादिषु अवशिष्टानि सर्वाणि अपि रूपाणि उक्तानि उच्चारितानि विशेषश्च एतद्धातुविषये पठितः। तदनन्तरं मुदहर्षे इति धातोः मोदते मुमुदे इत्यादीनि रूपाणि दृष्टानि। तदनन्तरं ददधातोः ददते ददेते ददन्ते इत्यादीनि रूपाणि दृष्टानि। लिटि तु तत्र कश्चन विशेषः न शसतदवादिगुणानाम् इति पठितः। तत्र शसेर्ददेर्वकारादीनां गुणशब्देन भावितस्य च यः अकारः तस्यैव तस्य एत्वाभ्यासलोपौ न स्तः न भवतः इति अस्य सूत्रस्य अर्थः दृष्टः। तेन एत्वाभ्यासलोपाभावे दददे दददाते दददिरे इत्यादीनि रूपाणि तत्र दृष्टानि। तदनन्तरं श्वदस्वर्द आस्वादने इति धातुद्वयं पठितम्। अयम् अनुभवे अकर्मकः रुचौ तु अनुभवे सकर्मकः रुचौ तु अकर्मकः भवति इति तत्र दृष्टः अर्थः। तत्र श्वद इत्यस्य षकारस्य सकारादेशविधानार्थं धात्वादेः शहसः इति सूत्रम् अस्माभिः पठितं। तत्र धातोः आदेः शस्य सः स्यात् इति अर्थः दृष्टः। सम्यक् सात्पदाद्योः इत्यनेन तत्र षत्वस्य निषेधः कृतः। निषेधः भवति नाम षत्वं न भवति, अनुस्वदते इत्यत्र सः विचारः कृतः। अन्यथा स्वदते स्वदेते स्वदन्ते इत्यादीनि रूपाणि तत्र दृष्टानि। ततः लिटि सस्वदे किञ्च स्वर्धधातोः स्वर्धते सस्वर्धे इत्यादीनि रूपाणि दृष्टानि। तदनन्तरम् ऊर्धमाने क्रीडायाञ्च इति धातुः तत्र पठितुम् अस्माभिः आरब्धः। अत्र विशेषः उपधायाञ्च इति सूत्रं पठितं। तत्र उपधाभूतयोः रेफवकारयोः हल्वरयोः परतः इकः दीर्घः स्यात् इति सूत्रस्य अर्थः दृष्टः। ऊर्दते ऊर्देते ऊर्दन्ते इत्यादीनि रूपाणि लटि अस्माभिः साधितानि। नैव सूत्रमेव पठितम् अस्माभिः। ऊर्दते ऊर्देते इत्यादीनि रूपाणि तु वक्तव्यानि सन्ति। एतावान् भागः गतपाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं पठिताः। उबधायाञ्च सिपि धातोः इत्यतः धातोः इति रोरुबधाया दीर्घ इक इत्यतः रोरिक इति हलि च इत्यतः हलि इति चानुवर्तते। उपधयोरित्यर्थे उपधायामित्यार्षं तदाह धातोरित्यादि इत्येवं रीत्या तत्र सूत्रार्थः उपधायाञ्च इत्यस्य गते पाठे दृष्टः। अयञ्च अस्माकं क्रमे 43 पाठः अत्र बुहादिप्रकरणस्य प्रवृत्तः। अधुना तावत् अग्रे 53 पाठः। 43 इति न 53 पाठः। अधुना तावत् 54 पाठः
प्रकरणस्य अस्य अस्माकं क्रमे तत्र अग्रे भवति आरब्धः। समीचीनं। तत्र 54 अस्मिन् पाठे उच्यते। वयमादौ लट्लकारस्य क्रियापदानि वदामः ऊर्ध्वधातोः। सूत्रं तु अस्माभिः पठितमेव वर्तते, तन्नाम उपधायाञ्च इति। एवं किल। ऊर्धते इति एकं क्रियापदं मूले प्रदत्तं वर्तते। व्याख्याता कथयति ऊर्धत इति अत्र धातोः रेफवान्तत्वाभावात् रोर्वधायाः इत्यस्य हलि च इत्यस्य च अप्राप्तौ उपधायाञ्च इति आरम्भः। एवं खलु। नाम एतादृश उपधा दीर्घः रोर्वधाया दीर्घैकः इत्यनेन हलिच इत्यनेन चापि विधीयते, परन्तु तत्र ताभ्यां सूत्राभ्याम् अत्र प्राप्तिः न भवति, यतोहि निमित्ताभावः न भवति इति कृत्वा उपधायाञ्च इति आरम्भः क्रियते। सम्यक्। कथयति धातोः इत्यभावे पदाधिकारस्थत्वात् पदस्य उपधा भूतयोः इत्यर्थः स्यात् इति। एवं खलु। नाम धातोः इत्यभावे, धातोः इति यदि न पठ्येत, एवं खलु। सिवि धातोरुर्वा इत्यतः धातोः इति स्वीक्रियते खलु। तत्पदं यदि अस्मिन् सूत्रे न स्यात्, नाम अनुवृत्त्या न गृह्येत, तदेव कथयति पदाधिकारस्थत्वात्। नाम पदाधिकार इदं सूत्रं भवति किम्, उपधायाञ्च इति। पदस्य उपधा भूतयोः इत्यर्थः स्यात्। नाम पदस्य इति उपधा भूतयोः तत्र दीर्घः भवति इत्येव अर्थः स्यात्। तेन किं कथयति, ततश्च क्विबन्ते ऊर्ध् इत्यत्र एव स्यात्, ऊर्धते इत्यादौ न स्यात्। सम्यक्। क्विबन्तत्वात् प्रातिपदिकत्वं, प्रातिपदिकत्वात् सुबुत्पत्तिः, सुबुत्पत्तेः परं सोर्लोपे सति ऊर्ध् इति पदं सिद्धं भवति। तस्य पदस्य एव उपधः भूतस्य उकारस्य दीर्घः स्यात्, यदि उपधायाञ्च इत्यत्र धातोः इत्यस्य अनुवर्तनं न क्रियेत इति भावः। समीचीनं। प्रत्युदाहरणं प्रस्तौति व्याख्याता। रेफवकारयोः रेयोः इति जातमस्ति, रयोः इति कर्तव्यं। यदि भवतामपि अयं दोषः अस्ति तर्हि परिष्करणीयः, अन्यथा चिन्ता नास्ति। आम्। रेफवकारयोः किम्, एवं खलु सूत्रार्थे उक्तं खलु, रेफवकारयोः हल्परयोः इत्यस्ति। उपधा भूतयोः रेफवकारयोः हल्परयोः परतः इकः दीर्घः भवति, एवं खलु। तर्हि तत्र उच्यते, यदि रेफवकारयोः इति नोच्येत तर्हि तदेव उक्तं पुष्यति, एवं खलु। तर्हि प्रकृते उपधा भूतः यः वर्तते षकारः, तस्मात् परतः हल् अस्ति विकरणस्य यकारः, परन्तु एषः षकारः पुष् इत्यत्र, पुष्य इत्यत्र, नाम शनासहितः यः अस्ति धातुः सः पुष्य इत्यत्र अयं यः षकारः वर्तते सः रेफभिन्नः वर्तते, वकारभिन्नश्च वर्तते। अतः रेफवकारयोः इति नोच्येत तर्हि अत्रापि पकारोत्तरवर्तिनः उकारस्य दीर्घः स्यात्, पूष्यति इति अनिष्टं रूपं स्यात् इति भावः। अपरं प्रत्युदाहरणं तत्र चर्च्यते, हल्परयोः किम् इति। नाम याभ्यां रेफहकाराभ्यामपि परतः हल् अपेक्षितः, व्यञ्जनं किमपि अपेक्षितं। यतः ऊर्ध् इत्यत्र रेफात् परतः दकारः अस्ति। कथयति चिरिणोति इति इत्यस्ति। तर्हि चिरिणोति इत्यत्र चिर् धातुः इति चिन्तयामि। स्वादिगणस्थः अयं धातुः, श्नु इति स्वादिभ्यः श्नुः इति, श्नु इति विकरणप्रत्ययः भवति, स नु इति अवशिष्यते, चिरिणोति इति भवति। अथवा चिरि इत्येव धातुः अस्ति वा इति द्रष्टव्यं। तत्र
चिर् इत्यत्र यः रेफः वर्तते खलु, तस्मात् परतः हल् नास्ति. कः अस्ति? रि. रेफात् परतः इ अस्ति. चिरिहिंसायां सत्यम् इत्येव धातुः वर्तते. चिरिणोति, चिरिणुतः, चिरिण्वन्ति इदित् नास्ति सः धातुः, इकारान्तः वर्तते. अग्रे पठिष्यते स्वादिगणे. सम्यक्. अस्तु. तर्हि प्रकृते हल्परयोः इति नोच्येत. तर्हि अत्र रेफः यः वर्तते तस्मात् परतः हल् नास्ति. कः अस्ति? इकारः अस्ति. स च धातोः उपधाभूतोऽपि वर्तते. कः? रेफः. तस्मात् पूर्वं तत्र इक् अपि अस्ति. कः? इकारः अस्ति. तर्हि यदि हल्परयोः इति नोच्येत तर्हि प्रकृते अपि चकारोत्तरवर्तिनः इकारस्य दीर्घः स्यात्. चीरिणोति अनिष्टं रूपं स्यात्. तदिदम् अनिष्टं रूपं यथा न स्यात् तदर्थं तत्र चिरिणोति इत्येव उच्यते. नाम तत्र हल्परयोः इत्युच्यते. चिरि इत्यत्र तु रेफात् परतः हल् नास्ति, उर्द् इतिवत्. अतः चकारोत्तरवर्तिनः इकारस्य दीर्घोऽपि न भवति इति भावः. सम्यक्. अग्रे पुनः प्रत्युदाहरणं प्रस्तौति. इकः किम् इति कथयति. नाम इक् इति कुतः उच्यते? नाम इकः एव दीर्घः अपेक्षितः. कथयति नर्दति. नर्दति इत्यत्र अन्यत् सर्वमपेक्षितं तत्सर्वम् अस्ति. धातुत्वम् अस्ति, रेफात् परतः हल् अस्ति. परन्तु रेफात् उपधाभूतात् रेफात् पूर्वम् इक् नास्ति. कः अस्ति? अकारः अस्ति. किमुत्तरवर्ती सः अकारः? नकारोत्तरवर्ती सः अकारः वर्तते. तस्य तु दीर्घः न भवति, यतोहि स इक् प्रत्याहारस्थः नास्ति. यदि इक् इति नोच्येत, इकः इति नोच्येत, तर्हि प्रकृतेः दीर्घे सति नार्दति इति अनिष्टं रूपं स्यात् इति भावः. सम्यक्. एवञ्च विविधैः प्रत्युदाहरणैः उपधायाञ्च इति सूत्रम् अस्मान् इतोपि सूक्ष्मतया बोधितवान् व्याख्याता. मूले तु यद्यपि इदं न चर्चितं तथापि. अस्तु. तर्हि लटिकानि रूपाणि ऊर्दते, ऊर्देते, ऊर्दन्ते, ऊर्दसे, ऊर्देथे, ऊर्दध्वे, ऊर्दे, ऊर्दावहे, ऊर्दामहे. एवं किल. ततः अग्रे कथयति ऊर्दाञ्चक्र इति. मूले लिटः रूपं प्रदत्तं वर्तते. ऊर्दाञ्चक्रे कथयति इजादित्वात् आम्. नाम इजादिः अयं धातुः वर्तते. गुरुमाश्चास्ति. कथयति क्रिञ्चानुपयुज्यते इत्यनुप्रयोगः. क्रिञ्चानुपयुज्यते इत्यनेन क्रियप्रत्याहारस्य अनुप्रयोगो भवति. अतः त्रिविधानि रूपाणि अत्र भविष्यन्ति. ऊर्दाञ्चक्रे ऊर्दां बभूव ऊर्दामासा. तर्हि कथम्? ऊर्दाञ्चक्रे ऊर्दाञ्चक्रिरे ऊर्दाञ्चक्राते ऊर्दाञ्चक्रिरे ऊर्दाञ्चकृषे ऊर्दाञ्चक्राथे ऊर्दाञ्चकृष्ठे एवम् अग्रे किं कथम्? ऊर्दान् चक्रे ऊर्दाञ्चक्रिवहे ऊर्दाञ्चक्रिमहे. लुटि ऊर्दिता ऊर्दितारौ ऊर्दितारः ऊर्दितासे ऊर्दितासाथे ऊर्दिताथे ऊर्दिताहे ऊर्दितास्वहे ऊर्दितास्महे. लृटि ऊर्दिश्यते ऊर्दिश्येते ऊर्दिश्यन्ते ऊर्दिश्यसे ऊर्दिश्येथे ऊर्दिश्यध्वे ऊर्दिश्ये ऊर्दिश्यावहे ऊर्दिश्यामहे. ततश्च तत्र लोटि ऊर्दताम् ऊर्देताम् ऊर्दन्ताम् ऊर्दथा ऊर्दस्व ऊर्देधाम् ऊर्दध्वम् ऊर्दै ऊर्दावहै ऊर्दामहै. सम्यक्. ततश्च तत्र लङ्लकारे आडागमः भविष्यति. यतोहि अजादिः धातुः. आऊर्दत वृद्धिः. आटश्च वृद्धिः. एवं खलु. आऊर्दत आऊर्देताम् और्दन्त और्दथाः और्देथाम् और्दध्वम् और्दे और्दावहि और्दामहि. आशीर्लिङ्गि क्षन्तव्य विधिलिङ्गि. ऊर्देत ऊर्देयाताम् ऊर्देरन् ऊर्देथाः ऊर्देयाथाम्
ऊर्देध्वम् ऊर्देय ऊर्देवहि ऊर्देमहि। आशीर्लिङ्गे ऊर्दिशीष्ट ऊर्दिशीयास्ताम् ऊर्दिशीरन् ऊर्दिशीष्ठाः ऊर्दिशीयास्थाम् ऊर्दिशीध्वम् ऊर्दिशीय ऊर्दिशीवहि ऊर्दिशीमहि। एवं रीत्या आशीर्लिङ्गे रूपाणि भवन्ति। एवं खलु। ततश्च तत्र अग्रे लुङ्लकारः भवति खलु। अत्रापि आडागमः वृद्धिः आटश्च इत्यनेन और्दिष्ट और्दिश और्दिशाताम् और्दिशत और्दिष्ठाः और्दिशाताम् और्दिध्वम् और्दिशि और्दिष्वहि और्दिष्महि। लृङ्लकारे अपि आडागमः वृद्धिश्च और्दिश्यता और्दिश्येताम् और्दिश्यन्त और्दिश्यथाः और्दिश्येथाम् और्दिश्यध्वम् और्दिश्ये और्दिश्यावहि और्दिश्यामहि इति लृङि च रूपाणि भवन्ति। सम्यक्। इदानीम् अग्रे कथयति कुर्देति मूले उक्तं पश्यन्तु। कुर्द खुर्द गुर्द गुद क्रीडायामेव नाम एते अग्रे चत्वारः धातवः कुर्द खुर्द गुर्द गुद एते क्रीडायामेव भवन्ति क्रीडार्थे भवन्ति इति भावः। व्याख्याता कथयति गुदेत्यपि पृथक् धातुः क्रीडायामेव इति अर्थनिर्देशः। क्रीडायामेव इति अर्थनिर्देशः सर्वेषामपि कृतः वर्तते। कथयति एवकार तु इतः अन्यत्र धात्वर्थनिर्देशस्य उपलक्षणत्वं ज्ञापयति इति। नाम एवकारः अत्र योजितः सः इतः अन्यत्र नाम क्रीडार्थात् अन्यत्र धात्वर्थनिर्देशस्य नाम धात्वर्थस्य यः निर्देशः वर्तते उपलक्षणत्वं ज्ञापयति। नाम उपलक्षणं ज्ञापयति वा अनुपलक्षणत्वं ज्ञापयति वा इति भाति। इतः अन्यत्र यदि स्यात् तर्हि तद् कथयितुम् एवकारस्य का अपेक्षा। एवकारेण तु कदाचित् निश्चयः स्यात् नाम क्रीडार्थे एव भवति अन्यार्थे न भवति। एषः किं कथयति व्याख्याता एवकारस्तु इतः अन्यत्र नाम तत्र क्रीडार्थात् अन्यत्र इति खलु। धात्वर्थनिर्देशस्य नाम धातोः अर्थः यः वर्तते धात्वर्थनिर्देशस्य उपलक्षणत्वं ज्ञापयति। नाम क्रीडार्थात् भिन्नः यः अर्थः अथवा क्रीडार्थात् भिन्नः यः धात्वर्थः तस्य निर्देशस्य उपलक्षणत्वं नाम तस्य निर्देशस्यापि अत्र ग्रहणं भवति इति भावः। परन्तु व्याख्यातुः वचनेन स्पष्टीकरणं न जायते यत् एवकारेण किं विवक्षितं। वस्तुतः एवकारेण तु नाम प्रकृते एकः अर्थः तु वयं स्पष्टः भवति खलु नाम क्रीडार्थे एव भवति अन्यस्मिन् अर्थे न भवति इति भावः। कथयति इतः अन्यत्र धात्वर्थनिर्देशस्य उपलक्षणत्वम् एवमेव अधुना वदामि। नाम प्रकृतस्थलात् भिन्नस्थले यः धात्वर्थः उक्तः भूसत्तायाम् एधवृद्धौ सम्यक् सः धात्वर्थनिर्देशः यः कृतः सः तु उपलक्षणभूतमात्रः। नाम तादृशः अपि अर्थः भवति सः अपि अर्थः भवति परन्तु तादृशः अथवा तत्तुल्यः अथवा अन्यः अपि कश्चन अर्थः धातूनां भवति सः एव अर्थः भवति इति न इति सूत्रकारस्य एवकारेण अत्र व्यवह्रियते ज्ञायते। एवं खलु कुर्द खुर्द गुर्द गुद एतेषां तु क्रीडार्थः एव एतेषां क्रीडार्थात् भिन्नः अर्थः नास्ति अतः एव इति एवकारः तत्र प्रयुक्तः। अन्यत्र एवकारः नास्ति तेन किं ज्ञायते नाम
तत्र यः धात्वर्थः भूसत्तायाम् इत्यादि सत्तादिः यः अर्थः उक्तः सः तु अन्यस्यापि अर्थस्य उत्पत्त्यादिकस्य अन्यस्यापि अर्थस्य उपलक्षणं भवति इति, नाम अन्यमपि अर्थं तत्र ज्ञापयति इति भावः। तर्हि इदमपि एकं प्रमाणं लब्धं, नाम धातूनाम् अनेकार्थत्वात्। कुर्दादिषु चतुर्षु एवकारं, नाम क्रीडायाम् एव इति एवकारं पठति, एवं खलु इति मूलतः धातुपाठे अपि स्यात् इति चिन्तयामि। अत एव तत्र अन्यत्र धातूनां धात्वर्थनिर्देशः यः वर्तते सः उपलक्षणभूतः, नाम अन्येषामपि अर्थस्य ग्रहणं कारयति अथवा अन्येपि अर्थाः सम्भवन्ति इति ज्ञापयति इति भावः। एवं किल। अग्रे कथयति कूर्दत इति। कुर्द इति अस्ति, कथयति उपधायाञ्च इति दीर्घः। कूर्दते, कूर्देते, कूर्दन्ते, कूर्दसे, कूर्देथे, कूर्दध्वे, कूर्दे, कूर्दावहे, कूर्दामहे इति लट् लकारः। लिटि एकं रूपम् अग्रे ददाति, चुकूर्द इति। कूर्द कूर्द ए, कूकूर्द ए, ह्रस्वः कुकूर्द ए, कुहोश्चुः चुकूर्द ए, चुकूर्दे इति रूपम् अत्र सिद्धं भवति। अत्रापि उपधायाञ्च इत्यस्य अत्रापि सर्वत्र प्रवृत्तिः अस्ति एव। तर्हि कथं लिटिरूपाणि? चुकूर्दे, चुकूर्दाते, चुकूर्दिरे, चुकूर्दिशे, चुकूर्दाथे, चुकूर्दिध्वे, चुकूर्दे, चुकूर्दिवहे, चुकूर्दिमहे। लिटि क्षन्तव्यः लुटि, कूर्दिता, कूर्दितारौ, कूर्दितारः, कूर्दितासे, कूर्दितासाथे, कूर्दिताध्वे, कूर्दिताहे, कूर्दितास्वहे, कूर्दितास्महे। एवं खलु लृटि। कूर्दिष्यते, कूर्दिष्यते, कूर्दिष्येते, कूर्दिष्यन्ते, कूर्दिष्यसे, कूर्दिष्येथे, कूर्दिष्यध्वे, कूर्दिष्ये, कूर्दिष्यावहे, कूर्दिष्यामहे। लोटि कूर्दतां, कूर्देतां, कूर्दन्तां, कूर्दधाः, कूर्देथां, कूर्दध्वं, कूर्दतै। क्षन्तव्यः द्विवचनमय किमुक्तं, मध्यमपुरुषे किमुक्तं? कूर्दस्व, कूर्देथां, कूर्दध्वम्। एवम् उत्तमपुरुषे कूर्दै, कूर्दावहै, कूर्दामहै। लङि अकूर्दत, अकूर्देताम्, अकूर्दन्त, अकूर्दथाः, अकूर्देथाम्, अकूर्दध्वम्, अकूर्दे, अकूर्दावहि, अकूर्दामहि। विधिलिङि कूर्देत, कूर्देयातां, कूर्देरन्, कूर्देथाः, कूर्देयाथां, कूर्देध्वं, कूर्देय, कूर्देवहि, कूर्देमहि। आशीर्लिङि कूर्दिशिष्ट, कूर्दिशीयास्तां, कूर्दिशीरन्, कूर्दिशिष्ठाः, कूर्दिशीयास्थां, कूर्दिशीध्वं, कूर्दिशीय, कूर्दिशीवहि, कूर्दिशीमहि। एवं खलु। लुङ् अकूर्दिष्ट, अकूर्दिशाताम्, अकूर्दिशत, अकूर्दिष्ठाः, अकूर्दिशाथाम्, अकूर्दिध्वम्, अकूर्दिशि, अकूर्दिष्वहि, अकूर्दिष्महि। सम्यक्। ततः विधिलिङि नैव लुङि जातं खलु, इदानीं लृङि अकूर्दिष्यत, अकूर्दिष्येताम्, अकूर्दिष्यन्त, अकूर्दिष्यथाः, अकूर्दिष्येथाम्, अकूर्दिष्यध्वम्, अकूर्दिष्ये, अकूर्दिष्यावहे, अकूर्दिष्यावहि, अकूर्दिष्यामहि। सम्यक्। यतोहि ङिन्लकारः अतः एत्वन्न भवति टितात्मनेपदानान्टेरे इत्यनेन। अग्रे खुर्द धातुः, अत्रापि उपधायाञ्च इति भवति। कथयति व्याख्याता उपधायाञ्च इति दीर्घः। कथं? तदेव खूर्दते, खूर्देते, खूर्दन्ते, खूर्दसे, खूर्देथे, खूर्दध्वे, खूर्दे, खूर्दावहे, खूर्दामहे। एवं किल। लिटि कथं रूपम्? अभ्यासे तदेव खूर्द ए इति खलु अवशिष्यते। तर्हि खकारस्य स्थाने तत्र अभ्यासे चर्चा, नाम कुहोश्चुः इति भवेत् वा? क ख तस्य स्थाने चुत्वं च छ
एवं किल। अथवा तत्र नाम कुहोष्ठुः इत्यनेन आदौ अस्य स्थाने नाम अभ्यासस्य कवर्गस्य चुत्वं भवति इति खलु उच्यते। अतः खकारः वर्तते तस्य स्थाने छकारः एवं खलु। छकारस्य च अभ्यासे चर्चा एवं खलु। चर्त्वेन चकारः आगच्छेत् चु इति। अतः चुकुः चुखूर्दे इति रूपं लिटि। चुखूर्दे चुखूर्दाते चुखूर्दिरे चुखूर्दिशे चुखूर्दाथे चुखूर्दिध्वे चुखूर्दे चुखूर्दिवहे चुखूर्दिमहे इति लिट् लुट्। खूर्दिता खूर्दितारो खूर्दितारः खूर्दि तासे खूर्दिता साथे खूर्दिता थे खूर्दिता हे खूर्दिता स्वहे खूर्दिता स्महे एवं खलु। तदनन्तरं खूर्दिश्यते खूर्दिश्येते खूर्दिश्यन्ते खूर्दिश्यसे खूर्दिश्येथे खूर्दिश्यध्वे खूर्दिश्ये खूर्दिश्यावहे खूर्दिश्यामहे लोट्। खूर्दतां खूर्देतां खूर्दन्तां अखूर्दस्व खूर्देथां खूर्दध्वम् अखूर्दे नैव खूर्दै खूर्दावहै खूर्दामहै एवं खलु। तदनन्तरं लङ् अखूर्दत अखूर्देताम् अखूर्दन्त अखूर्दथाः अखूर्देथाम् अखूर्दध्वम् अखूर्दे अखूर्दावहि अखूर्दामहि एवं किल। विधिलिङ् खूर्देत खूर्देयातां खूर्देध्वम् खूर्देथाः खूर्देयाथां नैव विधिलिङ्गे प्रथमपुरुषे कथं खूर्देत खूर्देयातां खूर्देरन् खूर्देथाः खूर्देयाथां खूर्देध्वं खूर्दे खूर्दावहे नैव खूर्दावहि नैव खूर्दे खूर्देय एवं खलु। खूर्देय खूर्दावहि खूर्दामहि खूर्देवहि खूर्देमहि। आशीर्लिङ्गे खूर्दिशिष्ठ खूर्दिशीयास्तां खूर्दिशीरन् खूर्दिशिष्ठाः खूर्दिशीयास्तां खूर्दिशीध्वं खूर्दिशीय खूर्दिशीवहि खूर्दिशीमहि एवं किल। तदनन्तरं लुङ् अखूर्दिष्ट अखूर्दिशाताम् अखूर्दिशत अखूर्दिष्ठाः अखूर्दिशाथाम् अखूर्दिध्वम् अखूर्दिशि अखूर्दिष्वहि अखूर्दिष्महि एवं किल। तदनन्तरं लृङि अखूर्दिष्यत अखूर्दिष्येताम् अखूर्दिष्यन्त अखूर्दिष्यथाः अखूर्दिष्येथाम् अखूर्दिष्यध्वम् अखूर्दिष्ये अखूर्दिष्यावहे नैव अखूर्दिष्ये अखूर्दिष्यावहि अखूर्दिष्यामहि एवं रीत्या खुर्दधातोः रूपाणि अत्र ज्ञेयानि। समीचीनम्। अग्रे कथयति तत्र व्याख्याता एवं गूर्दते इति। तत्रापि उबधायाञ्च इति भवति। गूर्दते गूर्देते गूर्दन्ते गूर्दसे गूर्देथे गूर्दध्वे गूर्दे गूर्दावहे गूर्दामहे एवं किल। तत्र विधिः नैव लिटि कथं तदेव कुहोश्चुः इत्यादिकं कृत्वा च छ ज नाम जकारः आगच्छति। जुगूर्दे इति भविष्यति। जुगूर्दे जुगूर्दाते जुगूर्दिरे जुगूर्दिशे जुगूर्दाथे जुगूर्दिध्वे जुगूर्दे जुगूर्दिवहे जुगूर्दिमहे लुटि। गूर्दिता गूर्दितारो गूर्दितारः गूर्दितासे गूर्दितासाथे गूर्दिताध्वे गूर्दिताहे गूर्दितास्वहे गूर्दितास्महे लृटि। गूर्दिश्यते गूर्दिश्येते गूर्दिश्यन्ते गूर्दिश्यसे गूर्दिश्येथे गूर्दिश्यध्वे गूर्दिश्ये गूर्दिश्यावहे
गूर्दिष्यामहे लोटि गूर्दतां गूर्देतां गूर्दन्तां गूर्दस्व गूर्देतां गूर्दध्वं गूर्दै गूर्दावहि गूर्दामहे लङि अगूर्दत अगूर्देताम् अगूर्दन्त अगूर्दथाः अगूर्देताम् अगूर्दध्वम् अगूर्दे अगूर्दावहि उगूर्दामहि विदृङि गूर्देत गूर्देयातां गूर्देध्वं क्षन्तव्य गूर्देत गूर्देयातां गूर्देरन् गूर्दथा गूर्दथाः गूर्देथां गूर्दध्वं गूर्दे गूर् लङि खलु मया उच्यमानानि वर्तन्ते आं तर्हि कथम् अगूर्दत अगूर्देताम् अगूर्दन्त अगूर्दथाः अगूर्देथाम् अगूर्दध्वम् अगूर्दे अगूर्दावहि अगूर्दामहि अधुना विधिलिङि वदामि गूर्देत गूर्देयातां गूर्देरन् गूर्देथाः गूर्देयाथां गूर्देध्वं गूर्देय गूर्देवहि गूर्देमहि आशीर्लिङ्गि गूर्दिशिष्ट गूर्दिशीयास्तां गूर्दिशीध्वं गूर्दिशीरन् गूर्दिशिष्ठाः गूर्दिशीयास्तां गूर्दिशीध्वं गूर्दिशीय गूर्दिशीवहि गूर्दिशीमहि लुङि अगूर्दिष्ट अगूर्दिशाताम् अगूर्दिशत अगूर्दिष्ठाः अगूर्दिशाथाम् अगूर्दिध्वम् अगूर्दिशि अगूर्दिष्वहि अगूर्दिष्महि लृङि अगूर्दिश्यत अगूर्दिशेताम् अगूर्दिश्यन्त अगूर्दिश्यथाः अगूर्दिशेथाम् अगूर्दिशेध्वम् अगूर्दिश्ये अगूर्दिश्यावहि अगूर्दिश्यामहि इति गूर्धधातोः रूपाणि अग्रे कथयति गोदते इति एवमस्ति किल गुदधातुः तत्र पठितः खलु अग्रे तत्र कथयति शपि लघुपदगुणः इति नाम गुद ता गुदशपत्ता पुगन्तलघुपदस्य च गोदशप गोद ता चितात्मनेपदानां डेरे गोदते इति भवति गोदते गोदेते गोदन्ते गोदसे गोदेथे गोदध्वे गोदे गोदावहे गोदामहे जुगुदे लिट् लकारे जुगुदे इति रूपं मूले प्रदत्तं वर्तते कथयति असंयोगाल् लिट् इति कित्वान् गुणः नाम पुगन्तलघुपदगुणः अत्र न भवति यतोहि असंयोगाल् लिट् इत्यनेन लिट् असंयोगाल् लिट् इत्यनेन लिटः अत्र कित्वं भवति अतः तर्हि कथं रूपाणि अन्यानि आम् जुगुदे जुगुदाते जुगुदिरे जुगुद्दिशे जुगुदाथे जुगुदिध्वे जुगुदे जुगुदिवहे जुगुदिमहे लोटि गोदिता गोदितारो गोदितारः गोदितासे गोदितासाथे गोदिताद्वे गोदिताहे गोदितास्वहे गोदितास्महे लृटि गोदिष्यते गोदिष्येते गोदिष्यन्ते गोदिष्यसे गोदिष्येथे गोदिष्यध्वे गोदिष्ये गोदिष्यावहे गोदिष्यामहे ततश्च लोटि गोदतां गोदेतां गोदन्तां गोदस्व गोदेथां गोदध्वं गोदै गोदावहै गोदामहै लङि अगोदत अगोदेताम् अगोदन्त अगोदथाः अगोदेथाम् अगोदध्वम् अगोदे अगोदावहि अगोदामहि विधिलिङि गोदेत गोदेयातां गोदेरन् गोदेथाः गोदेयाथां गोदेध्वं गोदयि गोदेय गोदेवहि गोदेमहि आशीर्लिङि गोदिशिष्ठ गोदिशीयास्तां गोदिशीरन् गोदिशिष्ठाः गोदिशीयास्थां गोदिशीयास्थां गोदिशीध्वं गोदिशीय गोदिशीवहि गोदिशीमहि लुङि अगोदिष्ट अगोदिशे अगोदिशाताम् अगोदिशत अगोदिशा अगोदिष्ठाः अगोदिशाथाम् अगोदिष्ठम् अगोदिशि अगोदिष्वहि अगोदिष्महि लृङि अगोदिष्यत अगोदिष्येताम् अगोदिष्यन्त अगोदिष्यथाः अगोदिष्येथाम् अगोदिष्यध्वम् अगोदिष्ये अगोदिष्यावहि अगोदिष्यामहि इति गुदधातोः रूपाणि अग्रे उच्यते धातुद्वयमस्ति अग्रे शूदेति मूले उक्तं खलु शूद नैव एकः एव धातुः शूदक्षरणे इत्यस्ति एवं किल कथयति क्षरणं प्रस्रवणं नाम प्रस्रवणविशेषः क्षरणमित्युच्यते प्रकृष्टतया श्रवणं स्रावक्रियाविशेषः क्षरणमित्युच्यते तस्मिन् अर्थे इदं भवति सूदते नाम धात्वादेशः सः इति पठितं खलु सूत्रं तेन षकारस्य सकारः भवति कथयति प्रस्रवति इत्यर्थः सूदते इत्यस्य अर्थः प्रस्रवति इत्यर्थः ततः कथयति धात्वादेः इति शस्य सः अलूपदत्वान्न गुणः क्व सूदते इत्यत्र अन्यथा सोदते इति भवति स्म इति भावः तर्हि कथं रूपाणि लटि सूदते सूदेते सूदन्ते सूदसे सूदेथे सूदध्वे सूदे सूदावहे सूदामहे अग्रे कथयति सुषूदे इति नाम लिटि एकं रूपं दत्तम् अस्ति खलु मूले सुषूदे इति कथयति
कथयति धात्वादेः इति शस्य सत्वे लिटि द्वित्वादौ नाम सूदसूद ए तस्थाने एषादेशः क्रियते खलु सः ए सूद नाम अभ्यासः ह्रस्वः सुसूद ए कथयति इणः परस्य आदेशसकारत्वात् षत्वम् एवं खलु। अतः तत्र तदेव आदेशप्रत्ययोः इत्यनेन सूत्रेण षकारस्य सकारो भवति इति भावः। सम्यक्। अपि च एतदर्थमेव नाम एतादृशषत्वं भवतु एतदर्थमेव तत्र धात्वादेशः इत्युच्यते इति एतादृशः विचारः अस्माभिः गतपाठे अपि दृष्टः। असीष्वदत् इत्यत्र तत्र उक्तं खलु नाम ननु धातुपाठे स्वदस्वर्द इत्येव सकारः नाम इत्येवं सकारः एव उपदिश्यताम्। एवञ्च धात्वादेशः इत्यपि मास्तु इति चेत् मैवं ण्यन्तात् लुङि असीष्वदत् इत्यत्र शकारश्रवणार्थकत्वात् धातुपाठे सकारस्यैव उपदेशे तु असीष्वद इत्यत्र सकारस्य आदेशसकारत्वाभावेन षत्वाभावसम्भवात्। तत्र असीष्वद इति उदाहरणं स्वीकृतं खलु इदमपि उदाहरणं स्वीकर्तुं शक्यते। किं सुषूदे नाम धातूनां षादित्वेन पाठप्रयोजने धात्वादेशः सः इत्यस्य च प्रयोजने सुषूदे इत्यपि स्वीकर्तुं शक्नुमः। तत्र असीष्वद इति प्रदत्तं तदपि शक्यते। सुषूदे इति सरलम् अस्ति तदपि स्वीकर्तुं शक्नुमः। अस्तु अग्रे कथयति तं विषयम् अत्र स्मारयन्नस्ति पुनरपि यः गतपाठे पठितः। कः विषयः? यदि धातुपाठे सकारस्यैव पाठः एवं किल तर्हि इडादेशसकारत्वाभावात् षत्वं न स्यात् इति एवं खलु मानवः नाम आदेशसकारभूतः अयं सकारः न स्यात् तर्हि आदेशप्रत्ययोः इति अन्यत्र यद्विधानं कृतं वर्तते तेन षत्वं न स्यात् इति खलु। अपि च न च आदेशप्रत्ययोः इति न कर्तव्यम् एवं खलु। अत्रैव धातुः तत्र सकारादित्वेन पठ्यतां षत्वस्य विधानान्तरमुच्यताम् इति चेत् ततः कथं पाणिनीयशब्दानुशासनस्य लाघवदृष्ट्या आदेशप्रत्ययोः इत्यस्य अन्यत्रापि अपेक्षा वर्तते अत्रापि अपेक्षा वर्तते। अतः सर्वमपि शब्दानुशासनधिया एव पाणिना विचिन्त्य इदं सर्वमपि कृतं वर्तते। नाम षोपदेशत्वं धात्वादेशः आदेशप्रत्ययोः इत्यादिकं सर्वं विचिन्त्यैव कृतं वर्तते सूत्रकारेण इति भावः। सम्यक् अग्रे कथयति षोपदेशे तु षस्य सत्वे सति आदेशसकारत्वात् षत्वं सूपपादमिति भावः एवं खलु। तर्हि आदेशभूतः सकारः लभ्यते इति कृत्वा आदेशप्रत्ययोः इत्यनेन षत्वं सरलतया सुष्ठुतया उपपादितं भवति इति भावः एवं खलु इति कश्चन विशेषः। अपि च लिटि तर्हि कथं रूपाणि सुषूदे सुषूदाते सुषूदिरे सुषूदिषे सुषूदाते सुषुदिध्वे सुषूदे सुषुदिवहे सुषूदिवहे सुषूदिमहे एवं रीत्या रूपाणि एवं किल। लोटि सूदिता सूदितारु सूदितारः यतोहि पौन्दलोपदगुणः न भवति यतोहि उपधायां प्रकृते लघुपदः नास्ति अतः तत्रापि अस्माभिः अवधानं कर्तव्यं। सम्यक्। सूदिता सूदितारु सूदितारः सूदितासे सूदितासाथे सूदिताध्वे सूदिताहे सूदितास्वहे सूदितास्महे लृट् सूदिश्यते सूदिश्यते सूदिश्यन्ते सूदिश्यसे सूदिश्येथे सूदिश्यध्वे सूदिश्ये सूदिश्यावहे सूदिश्यामहे लोट् सूदतां सूदेतां सूदन्तां सूदस्व सूदेतां सूदध्वं सूदै सूदावहै सूदामहे लङ् असूदता असूदेताम् असूदन्त असूदथाः असूदेथाम् असूदध्वम् असूदे असूदावहि असूदामहि एवं खलु। विधिलिङ् सूदेत सूदेयातां सूदेरं सूदेथाः सूदेथां सूदेया सूदेथां
पुनः वदामि, सूदेत सूदेयातां सूदेरन् सूदेथाः सूदेयाथां सूदेध्वं सूदेय सूदेवहि सूदेमहि। एवं खलु आशीर्लिङ्गे सूदिशिष्ठ सूदिशीयास्तां सूदिशीरन् सूदिशिष्ठाः सूदिशीयास्तां सूदिशीध्वं सूदिशीय सूदिशीवहि सूदिशीमहि। लुङ् असूदिष्ठ असूदिशाताम् असूदिशत असूदिष्ठाः असूदिशाथाम् असूदिध्वम् असूदिध्वम् असूदिशि असूदिष्वहि असूदिष्महि। लृङि असूदिष्यत असूदिष्येताम् असूदिष्यन्त असूदिष्यथाः असूदिष्येथाम् असूदिष्यध्वम् असूदिष्ये असूदिष्यावहि असूदिष्यामहि इत्येवं रीत्या लृङि च रूपाणि अत्र ज्ञेयानि। ततः अग्रे अत्र कश्चन विशेषः षकारादीनां धातूनां विषये, नाम षोपदेशाः ये धातवः वर्तन्ते तेषां धातूनां विषये कश्चन विशेषः अग्रे उच्यमानः वर्तते। तदर्थं नाम तस्य विशेषस्य अवगमनात् पूर्वं कांश्चन पक्षान् स्थापयन्नस्ति व्याख्याता। कथयति, ननु धातुपाठे के धातवः शादयः पठिताः, के वा सादयः, एवं खलु। सकारादीनपि धातून् पठित्वा संशयः स्यात्, अयमपि शादिः एव तु न स्यात् कदाचित् इति। अथवा शादीं पठित्वा एवं स्यात्, अस्य धात्वादेः शः इत्यनेन षत्वं भवेदेव वा, अथवा अत्र वस्तुतः अयं धातोः षकारः एव अस्ति इति, यस्य सत्वं न भवति इति। तदेव अत्र कथयति, नाम के धातवः शादयः पठिताः के वा सादयः कथयति। पाणिनिकृतशोपदेशपाठस्य इदानीं, नाम पाणिनिना शोपदेशः यः पाठः कृतः वर्तते तस्य अधुना कथयति परिभ्रष्टत्वात्, नाम अधुना सः पाठः यथावत् न लभ्यते, परिभ्रष्टः वर्तते। साक्षात् तस्य नाम टङ्कणदोषवशात् वा लेखकप्रमादवशात् वा एतावता इदमित्थन्तया वक्तुं न शक्यते। कथयति परिभ्रष्टत्वात् इत्याशङ्क्य। तर्हि नाम आशङ्का भवति खलु, कः धातुः सादिः, कः धातुः शोपदेशः, कः च धातुः सकारादिः, कः धातुः षकारादि, नाम धात्वादेः शः सः इत्यस्य विषये अन्तर्भवति यः धातुः, तादृशः कः वर्तते। यत्र स्वाभाव्येन एव सकारः वर्तते, षकारः नास्ति, तादृशश्च धातुः कः इति जिज्ञासा जायते। कथयति इति आशङ्का जायते। कथयति इत्याशङ्क्य पाणिनीयपरम्परासिद्धान् शोपदेशान् पठति, नाम पाणिनीयशिष्यपरम्परा या वर्तते, पाणिनीयशिष्यैः अस्माभिः तत्र एते धातवः षकारादयः वर्तन्ते, एते धातवश्च षकारादयः न सन्ति इति यत् परिगणनं कृतं वर्तते इति निर्दिष्टं यद् वर्तते, तत्र शिष्यपरम्परया तान् एकेन श्लोकेन पठति तान् धातून् इति भावः। अतः षकारादीन् धातून् ज्ञातुम् एषा अपि कारिका अतीव उपयोगिनी वर्तते। सम्यक् अस्तु, कारिका सकृत् पठ्यते। अत्र किमुच्यते, सेक् सृप् सृस् सेक् सृप् सृ str सृज str स्त्यान्ये दन्त्यजन्तशादयः एकाचः शोपदेशाः स्युः श्वष्क स्विद स्वद स्वञ्ज स्वपस्मिङः इति। नाम एषा कारिका या वर्तते, एषा अपि कारिका तत्र अनुष्टुप्वृत्ते एव वर्तते, अनुष्टुप् भवति इति भावः। ततः तत्र अस्याः कारिकायाः अथवा अस्य श्लोकस्य अधुना अर्थः अस्माभिः ज्ञेयः वर्तते। तत्र कथयति व्याख्याता, दन्त्यजन्तशादयः एकाचः, नाम अन्वयमुखेन कथयति, दन्त्यजन्तशादयः एकाचः शोपदेशाः स्युः इत्यन्वयः।
दन्त्यजन्त इति न दन्त्याजन्तषादयः षोपदेशाः स्युः नाम सेक् सृ सृप् सृज स्त्र्यस्त्यान्य नाम अत्र अस्मिन् पादे ये धातवः परिगणिताः तेभ्यः अन्यधातवः ये वर्तन्ते। अस्तु पश्यामः। आदौ दन्त्याजन्तषादयः इत्यस्य विग्रहं करोति किं दन्त्यश्च अच् च दन्त्याचौ एवं किल तौ अन्तौ एवं खलु दन्त्याजन्त इति खलु तं दन्त्यश्च अच् च दन्त्याचौ नाम विग्रहः उच्यमानः वर्तते कस्य दन्त्याजन्तषादयः कथयति दन्त्यश्च अच् च दन्त्याचौ दन्त्यः नाम तदेव दन्ते बहवः दन्त्याः ऋतुरसानां दन्ताः इत्युच्यते खलु सकारः दन्त्यसकारः अत्र उच्यते दन्त्यश्च अच् च दन्त्याचौ तौ अन्तौ नाम अव्यवहितपरौ यस्य एवं खलु नाम तौ अव्यवहितौ अपेक्षितौ सः दन्त्याजन्तः सः कः धातुविशेषः एवं खलु तथाविधः शः अर्थात् शकारः आदिः येषां ते दन्त्यजन्तषादयः इति दन्त्याजन्तषादयः इति खलु उच्यते नाम तदेव दन्त्याजन्तौ नाम दन्त्यवर्णः अपि च अच् अर्थात् स्वरः इत्येतौ अव्यवहितपरौ यस्य धातोः इति न दन्त्याजन्तषादयः यस्य सः दन्त्याजन्तः तथाविधः शः आदिः येषाम् आमाम् आदिः नाम आहत्य पदे बहुव्रीहिसमासः वर्तते खलु नाम तथाविधः शः नाम कीदृशः शः यस्मात् परतः दन्त्यवर्णः स्वरवर्णश्च अव्यवहितः भवति इति भावः एवं खलु तथाविधः शः आदिः येषां नाम तादृशः शकारः येषाम् आदौ वर्तते ते दन्त्याजन्तषादयः भवन्ति ते धातवः कथयति दन्त्यपरकः अचपरकश्च यः शकारः एवं नाम तादृशः शकारः यस्मात् परतः दन्त्यवर्णः भवति अचपरकः यस्माच्च दन्त्यपरकः अचपरकश्च यः शकारः यस्माच्च परतः अचवर्णः भवति यः शकारः तदादयः एकाचः धातवः तदादयः ये वर्तन्ते एकाचः धातवः इदानीं कृतसत्त्वाः अधुना तेषां सकारादेशः क्रियते सकारादित्वेन परिदृश्यमानाः अपि शकारादित्वेन पाणिनिना उपदिष्टाः प्रत्येतव्याः इत्यर्थः एवं खलु नाम दन्त्यपरकः अचपरकश्च यः शकारः नाम तादृशः शकारः यस्मात् परतः दन्त्यवर्णः कश्चन भवति ऋतुलसानां दन्ताः इत्युच्यते खलु अथवा अचपरकः नाम अच यस्मात् शकारात् परतः भवति स्वरः कश्चनापि तदादयः एकाचः धातवः नाम तादृशशकारः आदौ वर्तते येषाम् एकाचां धातूनां कथयति तदादयः एकाचः धातवः इदानीं कृतसत्त्वाः नाम अधुना धात्वादेशः सः इत्यनेन तेषां सकारः कृतः चेदपि कथयति कृतसत्त्वाः सकारादित्वेन परिदृश्यमानाः अपि नाम सकारादित्वेन दृश्यन्ते अथवा शकारादित्वेन दृश्यन्ते शकारादित्वेन पाणिनिना उपदिष्टाः प्रत्येतव्याः इत्यर्थः ते नाम तेषां परिभ्रष्टत्वात् सकारः एव आदौ दृश्यते यदि मूलधातुपाठे ते पाणिनिना वस्तुतः शकारादित्वेन उपदिष्टाः प्रत्येतव्याः नाम ज्ञेयाः इति अर्थः वर्तते कस्य दन्त्याजन्तषादयः एकाचः शोपदेशाः स्युः इत्यस्य कथयति
सादयः इति पाठे अपि एवमेव व्याख्येयं, नाम दन्त्याजन्तसादयः इति। एवं रीत्या यदि अस्याः कारिकायाः पाठः दृश्यते तर्हि तत्रापि एवमेव व्याख्यातव्यं। नाम दन्त्यपरकः यः सकारः, नाम यस्मात् परतः दन्त्यवर्णः कश्चन भवेत्, सकारात् परतः अथवा अचवर्णः स्यात्, एवं खलु, सः धातुः वस्तुतः षकारादिः एव धातुः वर्तते इत्येवं रीत्या व्याख्या अत्र कर्तव्या इति भावः। सम्यक् कथयति अजदन्त्यपराः शादयः शोपदेशाः इति भाष्यं, नाम भाष्यात् सङ्कलय्य इत्थं कारिकायां निवेशितम् इति भावः। अजदन्त्यपराः नाम अचपरकत्वं स्यात् वा अथवा दन्त्यपरकत्वं स्यात् वा, कस्य तस्य षकारस्य, नाम धात्वादौ विद्यमानस्य षकारस्य वा सकारस्य वा, सः धातुः शोपदेशः इत्येव तत्र चिन्तनीयम्। शोपदेशस्य धात्वादेः शस्सः इत्यस्य च तत्र प्रवृत्तिः भवति। सम्यक् कथयति शूदक्षरणे, नाम अधुनैव यः धातुः पठितः, कथयति शूदक्षरणे इत्यादयः अचपरकशोपदेशाः, एवं किल? वा न वा? तत्र अचपरकत्वं वर्तते खलु षकारात् परतः, अतः सः धातुः शोपदेशः वर्तते, उदाहृत्य दर्शयति यः धातुः अधुनैव अस्माभिः पठितः। अतः तत्र तदेव धात्वादेः शस्सः इति भवति इति भावः। कथयति ष्ठागतिनिवृत्तौ इत्यादयस्तु दन्त्यपरकशोपदेशाः इति, एवं खलु, नाम प्रकृते दन्त्यपरकः शोपदेशः एषः वर्तते। अर्थात् वस्तुतः षकारादपि प्राक्तनी स्थितिः अत्र सकारस्थितिरेव, नाम मूलतः एषः धातुः स्था इति भवति। तर्हि तत्र सकारात् परतः कः वर्तते? थकारः। सः कीदृशः? दन्त्यः, लृतुलसानां दन्ताः इति कृत्वा। आम्, यदा शोपदेशत्वेन पाठः क्रियते तदा ष्टुत्वेन थकारस्य स्थाने अपि ठकारः लभ्यते इति भावः, एवं खलु। तदेव कथयति ष्ठागतिनिवृत्तौ इत्यादयस्तु दन्त्यपरकशोपदेशाः इति। दन्त्यपरक यस्मात् षकारात् परतः दन्त्यवर्णः अथवा सकारात् परतः दन्त्यवर्णः भवति, तादृशाः एते शोपदेशत्वेन परिगणिताः इति भावः। कथयति दन्त्याजन्त इति किं? नाम प्रत्युदाहरणैः स्फुटीकरोति। नाम यत्र सकारः वा षकारः वा दन्त्यपरकत्वं न भजते, अपि च स्वरपरकत्वमपि न भजते, सः धातुः शादिः न भवति। कथयति दन्त्याजन्त इति किं? कथयति स्कुदि आप्रवणे, एवं खलु, चुस्कुन्ते। नाम तत्र पश्यन्तु, स्कुदि आप्रवणे इत्यत्र तत्र सकार स इति यः वर्णः वर्तते तस्मात् परतः न तु दन्त्यवर्णः कश्चन वर्तते, न च स्वरः वर्तते। ककारः दन्त्येषु न अन्तर्भवति, न च स्वरे अन्तर्भवति, अतः अत्र शोपदेशत्वमस्य नास्ति। चुस्कुन्दे अस्माभिः लिटि रूपं पठितं खलु। कथयति अत्र सकारो न दन्त्यपरकः नाप्यचपरकः, एवं खलु इत्यस्ति, एवं किल। चुस्कुन्दे यद्यपि अत्र आपत्ति, आमामां चुस्कुन्दे, सत्यं सत्यं। यदि अयमपि शोपदेशः स्यात्, ष्कुदि इति स्यात्, तर्हि अत्रापि चुस्कुन्दे इत्यत्र चकारोत्तरवर्ती यः उकारः तस्मात् परतः विद्यमानः यः सकारः तस्य आदेशप्रत्ययोः इत्यनेन षत्वं भवति स्म, चुष्कुन्दे इति अनिष्टं रूपं भवति स्म। अतः तदिदं तु नापेक्षितम्। अतः तत्र स एव धातुः शोपदेशः परिगणनीयः यस्य आद्यस्य सकारात् अथवा षकारात् परतः दन्त्यवर्णः अथवा अजवर्णो वा भवति इति भावः। ष्ठा इत्यादिषु तु शोपदेशात् अपि प्राक्तनस्थितिं विचिन्त्य तत्र निर्धारणं कर्तव्यं, यत् दन्त्यपरकत्वमस्ति वा अथवा अचपरकत्वं वर्तते वा, स्था इत्यादिषु इति भावः। सम्यक् अग्रे कथयति एकाचः किम्
एकाचः शोपदेशाः स्युः इत्युक्तं खलु। नाम सः धातुः एकाचपि अपेक्षितः। कथयति सोऽसूत्र्यते, अग्रे पठिष्यते सोऽसूत्र्यते इति उदाहरणं कथयति। सूत्रवेष्टने चुरादिर्दन्तः अनेकाच्, एवं खलु। नाम तत्र सूत्र इति अदन्तः अयं धातुः चुरादिषु पठ्यते। तर्हि तत्र प्रकृते सकारात् परतः ऊकारः दृश्यते, अच् अस्ति। अतः अयमपि शोपदेशत्वेन परिगण्येत तर्हि धातुः, परन्तु न परिगण्यते। कुतः? यतोहि तत्र अयम् एकाच् नास्ति, अनेकाच् अस्ति। अतः अयं सकारादिः एव वर्तते धातुः, शोपदेशत्वमस्य नैव उच्यते। अन्यथा सोऽसूत्र्यते इत्यत्रापि ओकारात् परतः विद्यमानस्य सकारस्य षत्वं स्यात्। सोऽशूत्र्यते इति तदनन्तरं त्र इत्यस्य तकारस्य ष्टुत्वेन टकारोऽपि भवेत्। नैव नैव नैव, सोऽशूत्र्यते इत्येव अनिष्टं रूपं स्यात्। अस्तु, यतोहि ऊकारेण व्यवधानमस्ति खलु, ष्टुत्वं न भवति यदि षत्वं स्यात् तर्हि। अस्तु, अग्रे कथयति यद्यप्येकाचः इति भाष्ये न दृश्यते, एवं किल, तथापि यं विधौ सोऽसूच्यते इति भाष्यं तत्र मानम् इति बोध्यम्, एवं खलु। तत्र एकाचः इति भाष्ये न दृश्यते, एवं खलु। क्व प्रकृते एकाचः शोपदेशः इति, एवं खलु। तथापि यं विधौ नाम अग्रे धातोरेकाचो हलादेः क्रियासमव्यवहारे यं, तत्र सोऽसूच्यते इति भाष्ये प्रयोगः कृतः। सूचि सूत्रि मूत्र्यर्थ्यर्थि इत्यादि एकं वार्तिकं पठिष्यते। धातोरेकाचो हलादेः क्रियासमव्यवहारे यङ् इत्यत्र तत्र इदं रूपं साधयिष्यते। भाष्ये च इदं प्रयुक्तं वर्तते। यदि अनेकाचः अपि धातवः अत्र गृहीताः स्युः तर्हि भाष्यकारः सोऽसूच्यते इति यङन्तत्वेन प्रयोगं न कुर्यात्, परन्तु सोऽशूच्यते इति यङन्तत्वेन प्रयोगं कुर्यात् इति भावः। नाम सूत्र इति धातुः यः वर्तते वेष्टनार्थे, तमपि अत्र षादित्वेन गृह्णाति स्म इति भावः। परन्तु भाष्यव्यवहारेण इदं ज्ञायते यत् एकाचः एव धातवः अत्र ग्राह्याः इति भावः। सम्यक्, अग्रे कथयति एवञ्च साधसंसिद्धौ इत्यादौ सकारपाठस्य एव, नाम साधः इत्यपि तद् प्रायः एकाच् नास्ति। कथयति सकारपाठस्य एव दृश्यमानत्वे अपि शोपदेशत्वम् अनेकाच् नास्ति, एकाच् एव अस्ति, साधु इति। तत्र अकारः तु अनुनासिकत्वात् लुप्यते, एवं खलु। नाम एकपाठसकारस्य दृश्यमानत्वेपि शोपदेशत्वमेव, नाम तत्र सकारत्वेन पाठः दृश्यते चेदपि शोपदेशत्वमेव तस्य धातोः ग्राह्यम् इति भावः। सम्यक्, अग्रे कथयति ननु, परन्तु तत्र इदमपि अवगतं खलु, तत्र सेकसृप् किल, सृ स्त्र सृज स्त्र स्त्यै एतान् धातून् विहाय यः धातुः सकारादिः अथवा षकारादिः दृश्यते, तस्मात् परतः यदि अच् वर्तते अथवा दन्त्यवर्णः वर्तते तर्हि सः षादिः। तस्मात् अन्यः इति एते तत्र निषेधकोटौ एतेपि स्थापनीयः। सेकसृप् सृ स्त्र सृज स्त्र स्त्येभ्यः अन्ये इति भावः। एतेनान्तर्भवन्ति, यतोहि अत्र पश्यन्तु सर्वत्र सेक् इत्यत्र अजादिपरकत्वं वर्तते, सृप् इत्यत्रापि सृ इत्यत्रापि, स्त्र इत्यत्र दन्त्यपरकत्वं वर्तते, सृज इत्यत्र तत्र सृज स्वरपरकत्वं वर्तते, एवं खलु। स्त्र इत्यत्र दन्त्यपरकत्वं वर्तते,
च्य इत्यत्र दन्त्यपरकत्वं वर्तते, अतः अत्र अयं नियमः न उपतिष्ठते। एतान् विहाय एव दन्त्यादन्तढादयः एकाचः शोपदेशाः एकाचः शोपदेशाः स्युः इति तत्रैव अयं नियमः प्रवर्तते। अतः सेकसृज तेषाम् अत्र निषेधः अपि वक्तव्यः। सम्यक् कारिकायाः व्याख्यानं वयं कुर्वन्तः स्मः। इतोपि अस्य अन्तिमपादस्य अथवा श्वश्क स्विदिति इत्यादिकं किमर्थम् उक्तं तस्य व्याख्यानम् अग्रिमे पाठे करिष्यते। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति जणैर्पुण्यैर्महर्षिभिर्हर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च तत्र भुवादिप्रकरणस्यास्य अस्माकं क्रमे एषः 45तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।